दशमस्कन्धः अथ पञ्चत्रिंशोऽध्यायः 35th chapter युगलगीतम्। श्रीशुक उवाच गोप्य कृष्णे वनं याते तमनुद्रुतचेतसः कृष्णलीला प्रगायन्त्यो निन्युर्दुःखेन वासरान् गोप्य ऊचुः वामबाहुकृत वामकपोलो वल्गिदभ्रुरधरार्पितवेणुं कोमलाङ्गुलिभिराश्रितमार्गं गोप्यैरयति यत्र मुकुन्दः व्योमयानवनिता सह सिद्धैः विस्मितास्तदुपधार्य सलज्जाः काममार्गणसमर्पितचित्ताः कष्फलं ययुरपस्मृतनीव्यः हन्तचित्रमबलाशिनुतेदं हारहासौरसि स्थिरविद्युत् नन्दसूनुरयमार्तजनानां नर्मदोयर्हि पूजितवेणुः वृन्दशो व्रजवृषा मृगगावो वेणुवाद्य उरुदानि च शिक्षाः वृन्दशो व्रजवृषा मृगगावो वेणुवाद्य हृदचेतस आरात् दन्तदष्टकवलाधृतकर्णा निद्रिता लिखितचित्रमिवासन् बर्हिणस्तबगधातु पलाशैः बद्धमल्लपरिबर्हविडम्बः कर्हिचित् सबल आलिस गोपैः गासमाह्वयति यत्र मुकुन्दः तर्हि भग्नगतयः सरितो वै तत्पदाम्बुजरजोनिलनीतं स्पृहयतिर्वयमिवा बहुपुण्याः प्रेम व्यर्पितभुजास्तिमितापः अनुचरे समनुवर्णितवीर्य आदिपुरुषैवाचलभूतिः वनचरो गिरितटेषु चरन्तीर्वेणुनाह्वयति गासयदाहि वनलतास्तरव आत्मनि विष्णुं व्यञ्जयन्त्य इव पुष्पफलाढ्याः प्रणतभारविटपा मधुदाराः प्रेम हृष्टधनवः ससृजुस्म दर्शनीयतिलको वनमाला दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टम् आद्रियन्यर्हि सन्दितवेणुः सरसि सारसहंस विहङ्गाः चारुगीतहृतचेतस येत्य हरिमुपासत ते यतचित्ताः हन्तमीलितदृशो धृतमौनाः सह बलस्त्रगवतं सविलासः सानुसूक्षितिभृतो व्रजदेव्यः हर्षयन्यर्हि वेणुरवेण जातहर्षमुपरम्भति विश्वं महदधिक्रमण शङ्कितचेता मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवर्षत् सुमनोभिः छायया च निदधत्प्रतपत्रं विविध गोपचरणेषु विदग्धो वेणुवाद्यौरुदानि च शिक्षाः तव सुतः स प्रियदादरबिम्बे दत्तवेणुरणयत्स्वरजातिः सवनशस्तदुपधार्य सुरेशाः शक्रशर्वपरमेष्टिपुरोगाः कवय आनतकन्दरचित्ताः कष्फलं ययुरनिश्चिततत्त्वाः निजपदाब्जदलैर्ध्वजवज्रनीरजाङ्कुशविचित्रललामैः प्रजभुवः शमयं कुरतोदम् वर्ष्पदुर्यगतिरीडितवेणुः प्रजति तेन वयं सविलास वीक्षणार्पितमनोभव वेगाः
कुजगतिं गमिता न विदामः कष्पनेन कवरं वसनं वा मणिधर क्वचिदागणयन् गा मालयारयितगन्धतुलस्याः प्रणयिनोऽनुचरस्य कदांसे प्रक्षिपैव विमुक्तगृहाशाः कुन्ददाम कृतकौतुकवेषो गोपगोधनवृतो यमुनायां नन्दसूनुरनघे तव वत्सो नर्मदप्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलं मानयन्मलयजस्पर्शेन वन्दितस्तमुपदेवगणाय वाद्यगीतमणिभिः परिवौरुः वत्सलो व्रजगवां यदगध्रो वन्द्यमानचरणपतिवृद्धैः कृत्स्नगोदनमुपोख्य दिनान्ते गीतवेणुरनुगेडितकीर्तिः उत्सवं श्रमरुचापि दृशीणाम् उन्नयन् खुररजस्तुरितस्त्रक दित्सयेति सुहृदाशिषयेष देवकी जठरभूरुडुराजः मदविघूर्णितलोचन ईशन् मानदस्व सुहृदां वनमाल्ये बदर पाण्डुवदनो मृदुगण्डम् मण्डयन् कनककुण्डललक्ष्म्या यदुपतिर्द्विरदराजविहारो यामिनीपतिरिवैष दिनान्ते मुदितवक्त्र उपयाति दुरन्तम् मोचयन् व्रजगवां दिनतापम् श्रीशुक उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायती रेमिरे हस्सु तच्चित्ताः तन्मनस्का महोदयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावन क्रीडायां गोपिकायुगलगीतं नाम पञ्चस्त्रिंशोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवन स्मरणं गोविन्द गोविन्द।